हे कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव, हे नाथ नारायण वासुदेव, हे नाथ नारायण वासुदेव। श्रीमद् भागवत जी का मूल पाठ चतुर्थ स्कंद का 8वां अध्याय, श्री ध्रुव जी का वनगमन। ओम श्री मैत्रेय उवाच इत्योदाहृतमाकर्ण्य भगवान् नारदस्तदा इत्योदाह्यतमाकर्ण्य भगवान् नारदस्तदा प्रीतः प्रत्याह तं बलं सद्वाक्यमनुकंपया। श्री मैत्रेय जी भगवान कहते हैं, हे ध्रुव की बात सुनकर भगवान नारद जी बड़े प्रसन्न हुए और उस पर कृपा करके इस प्रकार सदुपदेश देने लगे। हे कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेवाय, हे नाथ नारायण वासुदेवाय। ओम श्री नारदोवाच जनन्या विहिता पंथा सा वै निःश्रेयस्यते। जनन्या विहिता पंथा सा वै निःश्रेयस्यते। भगवान वासुदेवस्त्वं भज तत्प्रवणात्मनः। भगवान वासुदेवस्तं भज तत्प्रवणात्मना। धर्मार्थ काम मोक्षाख्यम धर्मार्थ काम मोक्षाख्यम याय चे आत्मनः। एकमेव हरिस्तत्र कारणं पादसेवनम्। एकमेव हरिस्तत्र कारणं पादसेवनम्। तत्तात गच्छ भद्रं ते तत्तात गच्छ भद्रं ते यमुनायास्तटं शुचि। पुण्यं मधुवनं यत्र सान्निध्यं पुण्यं मधुवनं यत्र सान्निध्यं नित्यदा हरे। स्नात्वानुशवनं तस्मिन् कालिन्द्या सलिले शिवे। कृत्वोचितानि अनुसन्नात्मना कल्पितासनः। प्राणायामेन त्रिवृता प्राणेन्द्रिय मनोमलम्। शनैर्व्यर्धस्या विद्यायेन् मनुष्यां गुरुणा गुरुम्। प्रसादाभिमुखं शाश्वतप्रसन्नवदने क्षीणम् सुनासं शुभ्रवं चारुकोपलं सुरसुन्दरम्। श्री नारद जी ने कहा, हे बेटा ध्रुव, तुम्हारी माता सुनीति ने तुम्हें जो कुछ बताया है वही तुम्हारे लिए परम कल्याण का मार्ग है। भगवान वासुदेव ही वह उपाय है, इसलिए तुम चित्त लगाकर उन्हीं का भजन करो। जिस पुरुष को अपने लिए धर्म, अर्थ, काम और मोक्ष रूप पुरुषार्थ की अभिलाषा हो, उसके लिए उनकी प्राप्ति का उपाय एकमात्र श्री हरि के चरणों का सेवन ही है। हे बेटा, तुम्हारा कल्याण होगा। अब तुम श्री यमुना जी के तटवर्ती परम पवित्र मधुबन को जाओ, वहां श्री हरि का नित्य निवास है। वहां भगवान श्री कालिंदी के निर्मल जल में तीनों समय स्नान करके नित्य कर्म से निवृत्त हो यथाविधि आसन बिछाकर स्थित भाव से बैठना। फिर रेचक, पूरक और कुंभक तीन प्रकार के प्राणायाम से धीरे धीरे प्राण, मन और इंद्रिय के दोषों को दूर कर धैर्य युक्त मन से परम गुरु श्री भगवान का इस प्रकार ध्यान करना। भगवान के नेत्र और मुख निरंतर प्रसन्न रहते हैं। उन्हें देखने से ऐसा मालूम होता है कि वे प्रसन्नता पूर्वक भक्त को वर देने के लिए उद्यत हैं। उनकी नासिका, भौहें और कपोल बड़े ही सुहावने हैं। वे सभी देवताओं में परम सुंदर हैं। हे कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेवाय, हे नाथ नारायण वासुदेवाय, हे कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेवाय। तरुणं रमणीयांगं, तरुणं रमणीयां मरुणोस्तेक्षणाधरं, तरुणं रमणीयां मरुणोस्तेक्षणाधरं प्रणताश्रयणं नृणं शरण्यं करुणार्णवं। श्रीवत्साङ्कं घनश्यामं, श्रीवत्साङ्कं घनश्यामं पुरुषं वावनमालिनं, श्रीवत्साङ्कं घनश्यामं पुरुषं वनमालिनं शङ्खचक्रगदा पद्मे रविव्याक्त चतुर्भुजम् किरीटिनं कुण्डलिनं, किरीटिनं कुण्डलिनौ केयूरवलयान्वितौ दर्शनीयतमं शान्तं मनोनयन वर्धनम्। पाद्भ्यां नखमणि श्रेण्या पाद्भ्यां नखमणि श्रेण्या विलसद्भ्यां समर्चितां नियतेनैकभूतेन सन्मनसा नियतेनैकभूतेन मनसा वरदर्शभम्। एवं भगवतो रूपं सुभद्रं एवं भगवतो रूपं सुभद्रं ध्यायतो मनः निर्वृत्त्या परया पूर्णं संपन्नं नानिवर्तते। उनकी तरुण अवस्था है, सभी अंग बड़े सुडौल हैं, लाल लाल होंठ और रत्नारी नेत्र हैं। वे प्रणत जनों को आश्रय देने वाले अपार सुखदायक शरणागत वत्सल और दया के समुद्र हैं। उनके वक्ष स्थल में श्री वस्त्र का चिन्ह है। उनका शरीर सजल जलधर के समान श्याम वर्ण। वे परम पुरुष श्याम सुंदर गले में वनमाला धारण किए हुए और उनकी चार भुजाओं में शंख चक्र गदा और पद्म सुशोभित है। उनके अंग प्रत्यंग किरीट कुंडल केयूर और कंकणादि आभूषणों से विभूषित हैं। गला कौस्तुभ मणि की भी शोभा बढ़ा रहा है तथा शरीर में रेशम की रेशमी पीताम्बर है। उनके कटि प्रदेश में कांचन की करधनी और चरणों में सुवर्णमय नूपुर पैजनी सुशोभित है। भगवान का स्वरूप बड़ा ही दर्शनीय शांत तथा मन और नयनों को आनंदित करने वाला है। जो लोग प्रभु का मानस पूजन करते हैं उनके अंतःकरण में भी हृदय कमल की कर्णिका पर अपने नख मणि मंडित मनोहर पादार बिंदों को स्थापित करके विराजते हैं। इस प्रकार धारणा करते करते जब चित्त स्थिर और एकाग्र हो जाए तब उन वरदायक प्रभु का मन ही मन इस प्रकार ध्यान करे कि वे मेरी ओर अनुराग भरी दृष्टि से निहारते हुए मंद मंद मुस्कुरा रहे हैं। भगवान की मंगलमयी मूर्ति का इस प्रकार निरंतर ध्यान करने से मन शीघ्र ही परमानंद में डूब कर तल्लीन हो जाता है और फिर वहां से लौटना नहीं। हे कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेवाय, हे नाथ नारायण वासुदेवाय, हे नाथ नारायण वासुदेवाय, हे नाथ नारायण वासुदेवाय। जप्यस्य परमो गुहा श्रूयताम्, जप्यस्य परमो गुहा श्रूयताम् ये नृपात्मज यं सप्तरात्रं प्रापठन्। यम सप्तरात्रं प्रपठन् पुमान् पश्यति खेचरान्। ओम नमो भगवते वासुदेवाय। हे राजकुमार, इस ध्यान के साथ जिस परम गुह्य मंत्र का जप करना चाहिए वह भी बतलाता हूँ। सुनो, इसका 7 जप करने से मनुष्य आकाश में विचरने वाले सिद्धों का दर्शन कर सकता है। वह मंत्र है ओम नमो भगवते वासुदेवाय। हे कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेवाय, हे नाथ नारायण वासुदेवाय, हे नाथ नारायण वासुदेवाय। हे कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेवाय। श्री राम जय राम। श्री राम जय राम। श्री राम जय राम जय जय राम। श्री राम जय राम जय जय राम। श्री राम जय राम जय जय राम। हे कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेवाय, हे नाथ नारायण वासुदेवाय, हे नाथ नारायण वासुदेवाय, हे नाथ नारायण वासुदेवाय, हे नाथ।